दशमस्कन्धः अथ चतुस्सप्ततितमोऽध्यायः 74th chapter. श्रीशुक उवाच एवं युधिष्ठिरो राजा जरासन्धवधं विभोः कृष्णस्य चानुभावं तं श्रुत्वा प्रीतस्तमब्रवीत्. युधिष्ठिर उवाच ये स्युः त्रैलोक्यगुरवः सर्वे लोकमहेश्वराः वहन्ति दुर्लभं लब्ध्वा शिरसैवानुशासनं स भवान् अरविन्दाक्षः दीनानामीशमानिनां धत्तेऽनुशासनं भूमन्तदत्यन्तविडम्बनं न हि एकस्याद्वितीयस्य ब्रह्मणः परमात्मनः कर्मभिर्वर्धते तेजः ह्रसते च यथा रवेः न वै तेजितः भक्तानामहमिति माधव त्वं तवेति च नानादि पशूनामिव वैकृता. श्रीशुक उवाच इत्युक्त्वा यज्ञे काले वव्रे युक्तान् सरित्विजः कृष्णानुमोदितः पार्थो ब्राह्मणान् ब्रह्मवादिनः द्वैपायनो भरद्वाजः सुमन्तुर्गौतमोऽसितः वसिष्ठः च्यवनः कण्वः मैत्रेयः कवशस्त्रितः विश्वामित्रो वामदेवः सुमतिर्जैमिनिः क्रतुः पैलः पराशरो गर्गो वैशम्पायन एव च अथर्वा कश्यपो धौम्यो रामो भार्गव आसुरिः वीतिहोत्रो मधुच्छन्दा वीरसेनो कृतव्रणः उपहूतास्तथा चान्ये द्रोणभीष्मकृपादयः धृतराष्ट्रः सहसुतो विदुरश्च महामतिः ब्राह्मणा क्षत्रिया वैश्या शूद्रा यज्ञदिदृक्षवः तत्नेयुः सर्वराजानो राज्ञा प्रकृतयो नृप तदस्ते देवयजनं ब्राह्मणा स्वर्णलाङ्गलैः कृष्ट्वा तत्र यथाम्नायं दीक्षयाञ्चक्रिरे नृपं हैमाकिलोपकरणा वरुणस्य यथा पुरा इन्द्रादयो लोकपाला विरिञ्च भवसंयुताः सगना सिद्धगन्धर्वा विद्याधरमहोरगाः मुनयः यक्षरक्षांसि खगकिन्नरचारणाः राजानश्च समाहूता राजपत्न्यश्च सर्वशः राजसूयं समीयुस्म राज्ञः पाण्डुसुतस्य वै मेनिरे कृष्णभक्तस्य सूपपन्नमविस्मिताः अयाजयन् महाराजं याजका देववर्चसः राजसूयेन विधिवत् प्राचेतसमिवामराः सौत्ये हृण्यवनीपालो याजकान् सदसस्पतीन् अपूजयन् महाभागान्यथावत् सुसमाहितः सदस्याज्ञार्हणार्हं वै विमृशन्तः सभासदः नाद्य गच्छन्ननैकान्त्यात् सह देवस्तदा ब्रवीत् अर्हति ह्यच्युतश्रेष्ठ्यं भगवान् सत्त्वतापतिः एष वै देवता सर्वा देशकालधनादयः यदात्मकमिदं विश्वं क्रतवश्च यदात्मकाः अग्निराहुतयो मन्त्राः सांख्यं योगश्च यत्परः एक एव अद्वितीयोऽसौ वेदनात्म्यमिदं जगत् आत्मनात्माश्रयः सभ्याः सृजत्यवतिहन्त्यजः विविधानीह कर्माणि जनयन् यदवेक्षया ईहते यदयं सर्वः श्रेयो धन्मादिलक्षणं तस्मात् कृष्णाय महते दीयता परमार्हणम् एवं चेत् सर्वभूतानामात्मनश्चार्हणं भवेत् सर्वभूतात्मभूताय कृष्णाय अनन्यदर्शिने देयं शान्ताय पूर्णाय दत्तस्यानन्त्यमिच्छता
इत्युक्त्वा सह देवो भूतूष्णीं कृष्णानुभाववित् तच्छ्रुत्वा तुष्टुवुः सर्वे साधु साध्विति सत्तमाः श्रुत्वा द्विजेरितं राजा ज्ञात्वा हार्दं सभासदां समर्हयदृषिकेशं प्रीतः प्रणयविह्वलः तत्पादावनिज्ञापः शिरसा लोकपावनीः स भार्यः सानुजामत्यः स कुटुम्बो वहन्मुदा वासोभिः पीतकौशेयैः भूषणैश्च महाधनैः अर्हयित्वा श्रुपूर्णाक्षः नाशकत् समवेक्षितुम् इत्थं सभाजितं वीक्ष्य सर्वे प्राञ्जलयो जनाः नमो जयेति नेमुस्तं निपेतुः पुष्पवृष्टयः इत्थं निशम्यदमघोषसुतस्पपीठान् उत्थाय कृष्णगुणवर्णनजातमन्युः उत्क्षिप्य बाहुमिदमाह सदस्यमर्षीं संश्रावयन् भगवते परुषान्यभीतः एषो दुरत्ययः काल इति सत्यवती श्रुतिः वृद्धानाम् अपि यद्बुद्धिः बालवाक्यैर्विभिद्यते योऽयं यात्रविदां श्रेष्ठा मामन्ध्वं बालभाषितं सदसस्पतयः सर्वे कृष्णो यत्सम्मतोऽर्हणे तपो विद्याव्रतधरान्यानविध्वस्तकल्मषान् परमर्षीन् ब्रह्मनिष्ठान् लोकपालैश्च पूजितान् सदस्पतीनतिक्रम्य गोपालः कुलपांसनः यथा काकः पुरोडाशं सपर्यां कथमर्हति वर्णाश्रमकुलापेतः सर्वधर्मबहिष्कृतः स्वैरवर्ती गुणैर्हीनः सपर्यां कथमर्हति ययाति नैषां हि कुलं शप्तं सद्भिर्बहिष्कृतं वृतापानरतं शश्वत् सपर्यां कथमर्हति ब्रह्मर्षिसेवितान् देशान् हित्वैते अब्रह्मवर्चसं समुद्रं दुर्गमाश्रित्य बाधन्ते तस्य वः प्रजाः एवमादीन्य भद्राणि बभाषे नष्टमङ्गलः न उवाच किञ्चित् भगवान् यथा सिंहः शिवारुतम् भगवन्निन्दनं श्रुत्वा दुस्सहं तत्सभासदः कर्णोऽपि धाय निर्जग्मुः शपन्तश्चेदीपं मृषा निन्दां भगवतः शृण्वन् तत्परस्य जनस्य वा ततो नापैति यः सोऽपि यात्यधः सुकृताच्युतः ततः पाण्डुसुता क्रुद्धा मत्स्यकैकयसृञ्जयाः उदायुधा समुत्तस्तुः शिशुपालजिघांसवः ततश्चैद्यस्त्वसम्भ्रान्तो जगृहे कट्कचर्मणि भर्त्सयन् कृष्णपक्षीयान् राख्यः सदसि भारत तावदुत्थाय भगवान् स्वानिवार्य स्वयं वृषा शिरक्षुरान्तचक्रेण जहारापततो रिपोः शब्दकोलाहलोऽप्यासीत् शिशुपाले हते महान् तस्यानुयायिनो भूपादुद्रुवुर्जीवितैषिणः चैद्यदेहोतितं ज्योतिः वासुदेवमुपाविशत् पश्यतां सर्वभूतानामुल्केव भुवि खाच्युता जन्मत्रयानुगुणितवैरसंरब्धया धिया ध्यायन्तन्मयतां यातो भावो हि भवकारणम् ऋत्विग्भ्यः ससदस्येभ्यः दक्षिणा विपुला मदात् सर्वान् सम्पूज्य विधिवत् चक्रेव भृतमेकराट् साधयित्वा क्रतुं रज्ञः कृष्णो योगेश्वरेश्वरः उवास कतिचिन्मासान् सुहृद्भिरभियाचितः ततोऽनुज्ञाप्य राजानम् अनिच्छन्तम् अपीश्वरः
ययो स भार्यः सामात्यः स्वपुरं देवकीसुतः वर्णितं तदुपाख्यानं मया ते बहुविस्तरम् वैकुण्ठवासिनोर्जन्म विप्रशापात् पुनः पुनः राजसूयावभृत्येन स्नातो राजा युधिष्ठिरः ब्रह्मक्षत्रसभामध्ये शुशुभे सुरराडिव राज्ञा सभाजिता सर्वे सुरमानवखेचराः कृष्णं क्रतुं च शंसन्तः स्वधामानि ययुर्मुदा दुर्योधनमृते पापं कलिं कुरुकुलामयं यो न सेहे श्रियं स्पीतां दृष्ट्वा पाण्डुसुतस्य तां यैरं कीर्तयेद्विष्णोः कर्म चैद्यवधादिकं राजमोक्षं वितानं च सर्वपापैः प्रमुच्यते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे शिशुपालवधो नाम चतुस्सप्ततितमोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।